ವಿಕಟ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿ ಚೈತ್ರ ಮಾಸದ ಕೃಷ್ಣ ಪಕ್ಷದ ಚತುರ್ಥಿ ತಿಥಿಯಂದು ಬರ್ತದೆ. ಈ ಬಾರಿ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿ ಶನಿವಾರದ ದಿನ ಬಂದಿದೆ. ಶಾಸ್ತ್ರಗಳ ಪ್ರಕಾರ ಶನಿವಾರದ ದಿನ ಬರುವ ಸಂಕಷ್ಟಹರ ಚತುರ್ಥಿ ತಕ್ಷಣ ಕಾರ್ಯಸಿದ್ಧಿ ಮಾಡ್ತದೆ. ಹಾಗಾಗಿ ಈ ದಿನ ನಾವು ಯಾವುದೆಲ್ಲ ಕೆಲಸ ಶುರು ಮಾಡ್ತೇವೋ ಅದರಲ್ಲಿ ನಮಗೆ ಸಿದ್ಧಿ ಸಿಗ್ತದೆ. ನಿಮಗೆ ಯಾವುದಾದರೂ ಕೆಲಸ ಶುರು ಮಾಡುವುದಿದ್ರೆ ಇವತ್ತು ಶುರು ಮಾಡ್ಬೋದು. ಇವತ್ತು ಈ ಕಾರ್ಯಸಿದ್ಧಿ ವಿಕಟ ಮಹಾಗಣಪತಿ ದೇವರ ಮಂತ್ರವನ್ನು ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ ಹಾಗೂ ಸಂಜೆ ಭಕ್ತಿಯಿಂದ ಕೇಳಿದ್ರೆ ಕಾರ್ಯಸಿದ್ಧಿಯಾಗುವುದರ ಜೊತೆ ಮಧ್ಯದಲ್ಲಿ ನಿಂತು ಹೋದ ಕೆಲಸವೂ ಸಹ ಮತ್ತೆ ಶುರುವಾಗಿ ಪೂರ್ಣವಾಗ್ತದೆ. ಪ್ರತಿಯೊಂದು ಸಮಸ್ಯೆಯೂ ಕೊನೆಗೊಳ್ತದೆ, ಭಯದಿಂದ ಮುಕ್ತಿ ಸಿಗ್ತದೆ ಮತ್ತು ಶೋಕವೂ ಕೂಡ ನಾಶವಾಗ್ತದೆ. ಇವತ್ತು ಈ ಒಂದು ಕೆಲಸ ಮಾಡಿದ್ರೆ ಅರ್ಧಕ್ಕೆ ನಿಂತ ಮನೋಕಾಮನೆಗಳು ಪೂರ್ತಿಗೊಳ್ತವೆ. ಆ ಕೆಲಸ ಏನಂದ್ರೆ, ಇವತ್ತು ಗಣಪತಿ ದೇವರಿಗೆ ಓಂ ದೂರ್ವ ಸಮರ್ಪಯಾಮಿ ಅಂತ ಹೇಳ್ತಾ 21 ಶುದ್ಧ ಗರಿಕೆ ಹುಲ್ಲುಗಳನ್ನು ಅರ್ಪಿಸಿ. ರಾಹುಕೇತು ದೋಷದಿಂದ ಮುಕ್ತಿ ಪಡ್ಕೊಳ್ಬೇಕಂದ್ರೆ ಇವತ್ತು 21 ಶುದ್ಧ ಗರಿಕೆ ಹುಲ್ಲುಗಳಿಗೆ ಹಳದಿ ಹಚ್ಚಿ ಗಣಪತಿ ದೇವರಿಗೆ ಅರ್ಪಿಸಿ. ಉತ್ತಮ ಫಲ ಶೀಘ್ರದಲ್ಲಿ ಪ್ರಾಪ್ತಿಯಾಗ್ತದೆ. 21 ಲಡ್ಡುಗಳ ನೈವೇದ್ಯವನ್ನು ಇವತ್ತು ಗಣಪತಿ ದೇವರಿಗೆ ಅರ್ಪಿಸಿದ್ರೆ ಜೀವನವಿಡೀ ನಿಮ್ಗೆ ನೀವು ಮಾಡುವ ಕೆಲಸದಲ್ಲಿ ಸಫಲತೆ ಸಿಗ್ತದೆ. ವಿಕಟ ಅನ್ನುವುದು ಗಣಪತಿ ದೇವರ ಒಂದು ರೂಪ. ಈ ರೂಪದಲ್ಲಿ ಗಣಪತಿ ದೇವರು ಕಾಮಾಸುರನನ್ನು ವಧಿಸಿದ್ರು. ವಿಕಟ ಅಂದ್ರೆ ದೊಡ್ಡ ಹಲ್ಲುಳ್ಳವರು ಅಥವಾ ದೊಡ್ಡ ಗಾತ್ರ ಇರುವವರು ಅಂತ. ನಿನ್ನೆ ನಾನು ಕೇಳಿದ ಪ್ರಶ್ನೆ, ಭದ್ರಲಕ್ಷ್ಮಿ ಸ್ತವಂ ಅಲ್ಲಿ ಲಕ್ಷ್ಮೀ ತಾಯಿಯ ಪ್ರಥಮ ನಾಮ ಯಾವುದು ಅಂತ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಎ ಶ್ರೀದೇವಿ. ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರು ಶಶಿಕಲಾ ಎಸ್ಕೆ. ಶಶಿಕಲಾ ಅವರೇ, ಇವತ್ತು ಈ ಮಂತ್ರವನ್ನು ಬೆಳಿಗ್ಗೆ, ಮಧ್ಯಾಹ್ನ ಹಾಗೂ ರಾತ್ರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳಿ ಅಂತ ಹೇಳ್ತಾ ಇವತ್ತಿನ ಪ್ರಶ್ನೆಯನ್ನು ನೋಡುವ. ವಿಕಟ ಗಣಪತಿ ಮಹಾಗಣಪತಿ ದೇವರ ಎಷ್ಟನೇ ಅವತಾರ? ಎ 4ನೇ ಅವತಾರ, ಬಿ 5ನೇ ಅವತಾರ, ಸಿ 6ನೇ ಅವತಾರ, ಡಿ 7ನೇ ಅವತಾರ. ಈ ಪ್ರಶ್ನೆಗೆ ಸರಿ ಉತ್ತರ ಕೊಟ್ಟವರಲ್ಲಿ ಒಬ್ಬರ ಹೆಸರನ್ನು ನಾಳಿನ ವಿಡಿಯೋದಲ್ಲಿ ಹೇಳ್ತೇನೆ. ಬನ್ನಿ ಈಗ ಈ ಶಕ್ತಿಶಾಲಿ ಕಾರ್ಯಸಿದ್ಧಿ ವಿಕಟ ಮಹಾಗಣಪತಿ ಮಂತ್ರವನ್ನು 108 ಬಾರಿ ಭಕ್ತಿಯಿಂದ ಕೇಳುವ. ಅದಕ್ಕಿಂತ ಮುಂಚೆ ಜೈ ವಿಕಟ ಗಣಪತಿ ಅಂತ ಕಮೆಂಟ್ ಮಾಡಿ. ಚಾನಲಿಗೆ ಹೊಸಬ್ರಾಗಿದ್ರೆ ಚಾನಲನ್ನು ಸಬ್ಸ್ಕ್ರೈಬ್ ಮಾಡಿ, ಹತ್ತಿರ ಇರುವ ಬೆಲ್ ಬಟನ್ ಪ್ರೆಸ್ ಮಾಡಿ, ಆಲ್ ಅನ್ನೋ ಆಪ್ಷನ್ ಅನ್ನು ಸೆಲೆಕ್ಟ್ ಮಾಡಿ. ಪರಂ ಬ್ರಹ್ಮ ಪರಂ ಧಾಮ ಪರೇಶಂ ಪರವಿಶ್ವೇಶ್ವರಂ ವಿಘ್ನ ನಿಘ್ನಾಕರಂ ಶಾಂತಂ ತ್ವಾಂ ನಮಾಮಿ ಗಜಾನನಂ ಸುರಾಸುರೇಂದ್ರೈ ಸಿದ್ಧೇಂದ್ರೈ ಸ್ತುತಂ ಸ್ತೌಮಿ ಪರಾತ್ಪರಂ ಸುರಪದ್ಮಾದಿನೇಶಂ ತು ಗಣೇಶಂ ಮಂಗಲಾಲಯಂ ಇದಂ ಸ್ತೋತ್ರಂ ಮಹಾಪುಣ್ಯಂ ವಿಘ್ನಶೋಕಹರಂ ಪರಂ ಯಃ ಪಠೇತ್ ಪ್ರಾತರುತ್ಥಾಯ ಸರ್ವವಿಘ್ನಾತ್ ಪ್ರಮುಚ್ಯತೆ. ಪರಂ ಬ್ರಹ್ಮ ಪರಂ ಧಾಮ ಪರೇಶಂ ಪರವಿಶ್ವೇಶ್ವರಂ ವಿಘ್ನ ನಿಘ್ನಾಕರಂ ಶಾಂತಂ ತ್ವಾಂ ನಮಾಮಿ ಗಜಾನನಂ ಸುರಾಸುರೇಂದ್ರೈ ಸಿದ್ಧೇಂದ್ರೈ ಸ್ತುತಂ ಸ್ತೌಮಿ ಪರಾತ್ಪರಂ ಸುರಪದ್ಮಾದಿನೇಶಂ ತು ಗಣೇಶಂ ಮಂಗಲಾಲಯಂ ಇದಂ ಸ್ತೋತ್ರಂ ಮಹಾಪುಣ್ಯಂ ವಿಘ್ನಶೋಕಹರಂ ಪರಂ ಯಃ ಪಠೇತ್ ಪ್ರಾತರುತ್ಥಾಯ ಸರ್ವವಿಘ್ನಾತ್ ಪ್ರಮುಚ್ಯತೆ. ಪರಂ ಬ್ರಹ್ಮ ಪರಂ ಧಾಮ ಪರೇಶಂ ಪರವಿಶ್ವೇಶ್ವರಂ ವಿಘ್ನ ನಿಘ್ನಾಕರಂ ಶಾಂತಂ ತ್ವಾಂ ನಮಾಮಿ ಗಜಾನನಂ ಸುರಾಸುರೇಂದ್ರೈ ಸಿದ್ಧೇಂದ್ರೈ ಸ್ತುತಂ ಸ್ತೌಮಿ ಪರಾತ್ಪರಂ ಸುರಪದ್ಮಾದಿನೇಶಂ ತು ಗಣೇಶಂ ಮಂಗಲಾಲಯಂ ಇದಂ ಸ್ತೋತ್ರಂ ಮಹಾಪುಣ್ಯಂ ವಿಘ್ನಶೋಕಹರಂ ಪರಂ ಯಃ ಪಠೇತ್ ಪ್ರಾತರುತ್ಥಾಯ ಸರ್ವವಿಘ್ನಾತ್ ಪ್ರಮುಚ್ಯತೆ. परं ब्रह्म परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु। गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकाहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकाहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकाहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकाहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकाहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकाहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकाहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकाहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं। विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननम्। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं। विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननम्। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं। विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननम्। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं। विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननम्। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं। विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननम्। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं। विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननम्। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं। विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननम्। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं। विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं। विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं। विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं। विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं। विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं। विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं। विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं। विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं। विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननम्। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं। विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननम्। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं। विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननम्। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं। विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननम्। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं। विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननम्। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं। विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननम्। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं। विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननम्। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। परं ब्रह्मा परं धाम परेशं परविश्वेश्वरं विघ्ननिघ्नाकरं शान्तं त्वां नमामि गजाननं। सुरासुरेन्द्रैः सिद्धेन्द्रैः स्तुतं स्तौमि परात्परं। सुरपद्मादिनेशं तु गणेशं मङ्गलालयम्। इदं स्तोत्रं महापुण्यं विघ्नशोकहरं परं। यः पठेत् प्रातरुत्थाय सर्वविघ्नात् प्रमुच्यते। ಧನ್ಯವಾದಗಳು.